अथ इन्द्रनीलपद्धतिः। हरिणा हरिनीलैश्च प्रतियत्नवतीं सदा अयत्नलभ्य निर्वाणामाश्रये मणिपादुकाम्। हरिणा हरिनीलैश्च प्रतियत्नवतीं सदा अयत्नलभ्य निर्वाणामाश्रये मणिपादुकाम्। हरिरत्नमरीचयस्तवैते नवनीलीरसनिर्विशेषवर्णाः श्रुतिमूर्धनि शौरिपादरक्षे फलितानोद्भवभेषजं भवन्ति। अलकैरिव बिम्बितैः श्रुतीनां हरिनीलैः सृजसि त्वमुन्मयूखैः। कमलादयितस्य पादरक्षे कर्णोदन्वति शैवलप्ररोहान्। अनघैर्हरिनीलपद्धतीनां प्रथमानैर्मणिपादुके मयूकैः। अधरीकुरुषे रथाङ्गपाणेः अमितामूर्ध्वमवस्थितस्य कान्तिम्। चरणावनि भाति सह्यकन्या हरिनीलद्युतिभिस्तवानुविद्धा। वसुदेवसुतस्य रङ्गवृत्तेः यमुनेव स्वयमागता समीपम्। अवधीरितदेवतान्तराणाम् अनघैस्त्वं मणिपादुके मयूखैः। हरिनीलसमुद्भवैर्विदत्से हरिसारूप्यमयत्नतो जनानाम्। नेत्रेषु पुंसां तव पादरक्षे नीलाश्मभासा निहिताञ्जनेषु। श्रिया समं संश्रितरङ्गकोशो निधि स्वयं व्यक्तिमुपैति नित्यम्। अभङ्गुरामच्युतपादरक्षे मान्यां महानीलरुचिं त्वदीयां। निःश्रेयसद्वारकवाटिकायाः शङ्के समुद्घाटनकुञ्चिकां नः। जीवयत्यमृतवर्षिणी प्रजाः तावकीदनुजवैरिपादुके। घोरसंसरणघर्मनाशिनी कालिकेव हरिनीलपद्धतिः। शतमखोपलभङ्गमनोहरा विहरसे मुरमर्दनपादुके। मणिकिरीटगणेषु दिवौकसां मधुकरीव मनोरमपङ्क्तिषु। अन्विच्छतां किमपि तत्त्वमनन्यदृश्यं सम्यक् प्रकाशजननी धृतकृष्णरूपा। पादावनि स्फुरसि वासवरत्नरम्या मध्ये समाधिनयनस्य कणीनिकेव। मातः सलीलमधिगम्य विहारवेलां कान्तिं समुद्वहसि काञ्चनपादुके त्वम्। लक्ष्मीकटाक्षरुचिरैर्हरिनीलरत्नैः लावण्यसिन्धुपृशतैरिव रङ्गधाम्नः। क्लृप्तावकुण्ठनविधिर्मणिपादरक्षे नीलांशुकैर्वलभिदश्म समुद्भवैस्ते। सङ्गच्छते मुनिजनस्य मतिः समाधौ रात्रौ समस्तजगतां रमणेन लक्ष्म्याः। द्रष्टुं कदाचन पदावनि नैव जन्तुः शक्नोति शाश्वतनिधिं निहितं गुहायाम्। कृष्णानुरूपहरिनीलविशेषदृश्या सिद्धाञ्जनं त्वमसि यस्य न देवि दृष्टेः। प्रत्येमिरङ्गनृपतेर्मणिपादुके त्वां कृष्णान्तरङ्गरुचिभिर्हरिनीलरत्नैः। विश्वापराधसहनाय पदं तदीयं विश्वम्भरां भगवतीं समये भजन्तीं। मत्वामशीं परिमितां भवती तदन्यां वैकुण्ठपादरसिके मणिपादुके स्वान्। अङ्क्ते स्वयं किरणलेपिभिरिन्द्रनीलैः आशातटेषु ललितानपदानवर्णान्। वलमथनमणीनां धामभिस्तावकानां मधुरिपुपदरक्षे वासरैरव्यपेता। अभिसरणपराणां वल्लवीनां तदासीत् शमितगुरुभयार्ते शर्वरी काचिदन्या। शतमखमणिभङ्गैरुन्मयूखैर्दिशन्ति शरणमुपगतानां रङ्गनाथेन साम्यम्। प्रथयसि जगति त्वं पादुके हैतुकानाम् उपनिषदुपगीतां तत्क्रतो न्यायवार्ताम्। शतमखमणिभङ्गैरुन्मयूखैर्दिशन्ति शरणमुपगतानां रङ्गनाथेन साम्यम्। प्रथयसि जगति त्वं पादुके हैतुकानाम् उपनिषदुपगीतां तत्क्रतो न्यायवार्ताम्। परिचरति विधौ त्वां पादुके रङ्गभर्तुः पदसरसिजभृङ्गैर्भासुरैरिन्द्रनीलैः। प्रकटितयमुनौघा भक्तिनम्रस्य शम्भोः
परिणमयसि चूडा विष्णुपद्या प्रयागम् पदकिसलयसङ्गात् पादुके पत्रलश्रीः नखमणिभिरुदारैर्नित्यनिष्पन्नपुष्पा शतमखमणिनीला शौरिलावण्यसिन्धोः निबिडतमतमाला कापि वेलावणी त्वं त्वयि विनिहितमेतत् केऽपि पश्यन्ति मन्दाः शतमखमणिजालं शार्ङ्गिनः पादरक्षे वयमिदमिह विद्मः प्राणिनां भावुकानां हृदयगृहगुहाभ्यः पीतमन्दं तमिस्रम् क्लुप्तश्यामा मणिभिरसितैः कृष्णपक्षेन जुष्टा श्रेयः पुंसां जनयसि गतिं दक्षिणामुद्वहन्ति तेनास्माकं प्रथयसि परं पादुके तत्त्वविद्भिः मौलौ दृष्टां निगमवचसा मुक्तिकाला व्यवस्थां सद्भिर्जुष्टा समुदितविधुर्जैत्रयात्रा विनोदेषु आतन्वानारजनिमणघामिन्द्रनीलांशुजालैः चित्रं ख्याता कुमुदवनतः पादुके पुष्यसि त्वं व्याकोच त्वं विबुधवनिता वक्त्रपङ्केरुहाणां नित्यं लक्ष्मी नयनरुचिरैः शोभिता शक्रनीलैः सालग्रामक्षितिरिव शुभैः शार्ङ्गिनो रूपभेदैः साकेताधे समधिकगुणां सम्पदं दर्शयन्ति मुक्तिक्षेत्रं मुनिभिरखिलैः पादुके गीयसे त्वं पादन्यास प्रियसहचरीं पादुके वासगेहात् त्वामारुह्य त्रिचतुरपदं निर्गते रङ्गनाथे अन्तस्निग्धैरसुरमहिला वेणिविक्षेपमित्रैः श्यामच्छायं भवति भवनं शक्रनीलांशुभिस्ते याते बाह्याङ्गणमभियतः पादुके रङ्गभर्तुः सञ्चारेषु स्फुरति वितते शक्रनीलप्रभायाः विश्वक्सेन प्रभृतिभिरसौ गृह्यते वेत्रहस्तैः भ्रूविक्षेपस्तव दिविशदां नूनमाह्वानहेतुः अक्ष्णोरञ्जनकल्पनायवनिका लास्यप्रसूतेर्गतेः चिद्गङ्गा यमुना मुकुन्दजलधेर्वेलातमालाटवी कान्ताकुन्तलसन्तते श्रुतिवधू कस्तूरिकालङ्क्रिया नित्यं रत्नपदावने स्फुरति ते नीलामणिश्रेणिका निरन्तरपुरन्दरोपलभुवं द्युतिं तावकीम् अवैमि मणिपादुके सरणिसङ्गिनीं रङ्गिणः तदीयनवयौवनद्विरदमल्लगण्डस्थली गलन्मदझलञ्झला बहुलकज्जलश्यामिकां प्रतीमस्त्वं पादावनि भगवतो रङ्गवसतेः घनीभूतामित्तं पदकमलमाध्वीपरिणतिं स्फुरन्तः पर्यन्ते मदगरिमनिष्पन्दमधुप प्रसक्तिं यत्रैते विदधति महानीलमणयः नमतां निजेन्द्रनील प्रभवेन मुकुन्द पादुके भवति तमसा निरस्यति तमः कण्टकमिव कण्टकेनैव नमतां निजेन्द्रनील प्रभवेन मुकुन्द पादुके भवति तमसा निरस्यति तमः कण्टकमिव कण्टकेनैव इति कवितार्किकसिंहस्य सर्वतन्त्रस्वतन्त्रस्य श्रीमद्वेङ्कटनाथस्य श्रीमद्वेदान्ताचार्यस्य कृतिषु श्रीरङ्गनाथपादुकासहस्रे इन्द्रनीलपद्धतिर्विंशी।